श्रीशङ्करावतारोऽयं खण्डराजो महामतिः। तस्मै महालशेषाय मणिमल्लारये नमः। ऋषीणां यस्तपस्सिद्ध्या अवतीर्य महीतले, दैत्यानां नाशनाय तस्मै मणिमल्लारये नमः। यो वेदमयमास्थाय महाश्वमपराजितं, जघ्ने दैत्यरिपु तस्मै मणिमल्लारये नमः। पीतवस्त्रपरिधानः पीताभरणभूषितः, त्रैलोक्यवन्दित तस्मै मणिमल्लारये नमः। मार्गशीर्षे महामासे प्रत्यप्तं यन्महोत्सवः, योऽभीष्टदो विभुस्तस्मै मणिमल्लारये नमः। देवः प्रतापमार्तण्ड भैरव शत्रुकृन्तनः, सर्वापत्तिहर तस्मै मणिमल्लारये नमः। खण्डराज प्रसीद त्वं सर्वापत्तिमपाकुरु, पाहि मां त्वं प्रभो तुभ्यं मणिमल्लारये नमः। कायेन मनसा वाचा ये पराधा मया कृताः, तान् क्षमस्व प्रभो तुभ्यं मणिमल्लारये नमः। खण्डराजस्तुतिमिमां त्रिसन्ध्यं यः पठेन्नरः, सर्वान् कामान् साप्तेह शिवलोके महीयते। जय जय श्री खण्डराज स्तोत्रं विजयते। येळकोट येळकोट जय मल्हार सदानंदाचा येळकोट शुभं भवतु।